దశకం 78 శ్రీకృష్ణునకు రుక్మిణీ సందేశము. త్రిదశవర్ధకి వర్ధిత కౌసలం త్రిదశ దత్త సమస్త విభూతిమత్ జలధి మధ్యగతం త్వమభూషయో నవపురం వపురంచితరోచిషా ददुषिरेवत भूभृतिरेवतीं हलभृते तनयां विधिशासनात् महितमुत्सवघोषमपूपुषः समुदितैर्मुदितैः सह यादवैः अथ विदर्भसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि देवसहोदरः स्वयमदित्सत चेदि महीभुजे स्वतमसा तमसाधुमुपाश्रयन् चिरधृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितम् द्विजसुतोऽपि चतुर्णमुपाययौ तव पुरं हि दुरासदुरासदम् मुदमवाप च सादरपूजितः स भवतापहृता स्वयम् स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निजधीरतारहितया हितया प्रहितोऽस्म्यहम् तव हृतास्मि पुरैव गुणैरहं हरति मां किल चेदि नृपोऽधुना अयि कृपालय पालय मामिति प्रजगदे जगदेकपते तया असरणां यदि मां त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरासुतनोरतनोद्भृशं सुहृदयं हृदयं तव कातरम् अकथयस्त्वमथैनमये सखे तदधिका मम मन्मथवेदना सृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि ते क्षिणाम् प्रमुदितेन च तेन समं तदा रथगतो लघुकुण्डिनमेयिवान् गुरुमरुत्पुरनायक मे भवान् वितनुतां तनुतामखिलापदाम्